नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तु ते नमस्ते गरुडारूढे डोलासुरभयङ्करे सर्वपापहरे देवी महालक्ष्मी नमोस्तु ते सर्वज्ञे सर्वभरदे सर्वदुष्टभयङ्करे सर्वदुःख हरे देवी महालक्ष्मी नमोस्तु ते सिद्धिबुद्धिप्रदे देविमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोस्तु ते आद्यन्तरहिते देवी आदिशक्तिमहेश्वरी योगज्ञे योगसम्भूते महालक्ष्मी नमोस्तु ते कुसूक्ष्मे महारौद्रे महाशक्ति महादरे महापाप हरे देवी महालक्ष्मीनमोस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातः महालक्ष्मीनमोस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातः महालक्ष्मी नमोस्तु ते